नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। पर्यटनमेखलायाम् AI निर्मितबुद्धिद्वारा समूलपरिवर्तनं विलक्ष्य प्रमुख केरल अधिष्ठित IT संघः IBS सॉफ्टवेयर नाविक टेक्नोलॉजी इति नामकरणं कृतस्य अस्य नूतन AI संघः मातृस्थापनात् सम्पूर्णतया व्यतिरिच्य एव वर्तते इति संघमुख्यकार्यदर्शी श्री VK माथ्यूस् प्रास्थौत्। अस्मिन् मासे 23 दिने अस्य संघस्य नूतनसंरम्भस्य समारोहणं केरला मुख्यमंत्री श्री VD सतीशन् महोदयः निर्वक्ष्यति। आकाशयात्रा आतिथ्य वस्तुनिर्यातमेखलासु एव AI संविधानसाध्यताः परिपूर्णतया प्रयोजनीकर्तुमेव संघस्य पद्धतिः। प्रारम्भे 16 राष्ट्रेषु सेवनमारभ्य आगामिनि 5 वर्षाभ्यन्तरे 5,000 यूनां कर्म अवसराणि च प्रदातुं संघः उद्दिश्यति। अतीते केरळराज्य विधानसभा निर्वाचने कोट्टारक्कर विधानसभामण्डले श्री KN बालगोपालस्य विजयार्थं 4 रक्षिपुरुषा सेनाङ्गानि अस्य साहाय्यम् आचरितवन्तः इति व्यवहारे 4 रक्षिपुरुषा सेनाङ्गानि विरुद्ध्य व्यवहारं कर्तुं केरळगृहसङ्घः निश्चिकाय। एषः बालगोपालः विश्वासं कुर्यात् इति अस्य छायारूपं वीडियोद्वारा प्रकाश्य प्रचारणं कृतान् रक्षिपुरुषान् विरुद्ध्य एव व्यवहारः। कोट्टारक्कर विधानसभामण्डले पराजिता स्थानार्थी श्रीमती आयशा पोट्टी महोदया एव श्री बालगोपालं विरुद्ध्य अन्वेषणार्थं रक्षिपुरुषसङ्केतं प्राप्तवती अस्ति। धन्यवादः।